श्री गुरुभ्यो नमः हरि ओम श्री गणेशाय नमः श्री मात्रे नमः ओम लसद्भाडिमपाटलायै नमः श्रीमद्देवी भागवत महापुराण मूल पारायणं स्कंदम 6 अध्यायम 14 वसिष्ठर सापम् ओम नमः चंडिकायै जनमेजयोवाच मैत्रवरुणिरित्युक्तं नाम तस्य मुनि कथं वसिष्ठस्य महाभाग ब्रह्मणस्तनुजस्य किमसौ कर्मतो नाम प्राप्तवान् गुणतस्तथा ब्रूहि मे वदतां श्रेष्ठ कारणं तस्य नामजं व्यासोवाच निबोध नृपति श्रेष्ठ वसिष्ठो ब्रह्मणस्वतः निमिषापातनं त्यक्त्वा पुनर्जातो महाद्युतिः मित्रवर्णयोर्यस्मात् तस्मात् तन्नाम विश्रुतं मैत्रवर्णिरित्यं लोके सर्वत्र पार्थिव। राजोवाच कस्माच्छप्तस धर्मात्मा राज्ञा ब्रह्मात्मजो मुनिः चित्रमेतं मुनिं लग्नो राज्ञः शापोऽति दारुणः अनाकसं मुनिं राजा किमसौ शब्दवान् मुने कारणं वद धर्मज्ञ तस्य शापस्य मूलतः व्यासोवाच कारणं तु मया प्रोक्तं तव पूर्वं विनिश्चितं संसारोऽयं त्रिभिर्व्याप्तो राजन्माया गुणैः किल धर्मं करोतु भूपालः सरन्तु तापसा तपः सर्वेषां तु गुणैर्विद्धं नोज्ज्वलं तद्भवेदिह कामक्रोधापि भूताश्च राजानो मुनयस्तथा लोभाहङ्कारसंयुक्ताः चरन्ति दुश्चरं तपः यजन्ति क्षत्रिया ऋषीणासो निमिषप्तः तेन शब्दो मुनि पुनः दुःखात् दुःखतरं प्राप्ता उभावपि विदेर्बलात् द्रव्यशुद्धिक्रियाशुद्धिः मनसः शुद्धिरुज्ज्वलात् दुर्लभप्राणिनां भूप संसारे त्रिगुणात्मके पराशक्तिप्रभावोऽयं नोल्लङ्घ्य केनचित् क्वचित् यस्यानुग्रहमिच्छेत् सा मोचयत्येव तं क्षणात् महान्तोऽपि न मुच्यन्ते हरिब्रह्महरादयः पामरा अपि मुच्यन्ते यथा सत्यव्रतादयः तस्यास्तु हृदयं कोऽपि न वेत्ति भुवनत्रये तथापि भक्तवैश्येयं भवत्येव सुनिश्चितं तस्मात् तद्भक्तिरास्तेया दोषनिर्मूलनाय च रागदम्बादियुक्ता चेत् सा भक्तिर्नाशिनी भवेत्। इक्ष्वाकुकुलसम्भूतो निमिर्नाम नराधिपः रूपवान् गुणसम्पन्नो धर्मज्ञो लोकरञ्चकः सत्यवादी दानपरो याजको ज्ञानवाञ्छुषी द्वादशतनयो धीमान् प्रजापालनतत्परः पूरं निवेशयामास गौतमाश्रमनिधौ जयन्तः परसंज्ञं तु ब्राह्मणानां हिताय सह बुद्धिस्तस्य समुत्पन्ना यजेयमिति राजसी यज्ञेन बहुकालेन दक्षिणा संयुतेन च इक्ष्वाकुं पितरं वृष्ट्वा यज्ञकार्याय पार्थिवः कारयामास संभारं यथोत्तिष्ठं महात्मभिः भृगुमङ्गिरसं चैव वामदेवं च गौतमं वसिष्ठं च पुलस्त्यं च मुनीनां मन्त्रयामास सर्वज्ञान् वेदपारगान् यज्ञविद्याप्रवीणां च तापसान् वेदवित्तमान् राजा सम्प्रतसंभारः सम्पूज्य गुरुमात्मनः वसिष्ठं प्रागधर्मज्ञो विनयेन समन्वितः यज्ञेयं मुनिशार्दूलयाजपयस्व कृपानिधे कुरुस्त्वं सर्ववेत्तासि कार्यं मे कुरु साम्प्रतं यज्ञोपकरणं सर्वं समानीतं सुसंस्कृतं पञ्चवर्षसहस्रं तु दीक्षां कर्तुम् अतीक्ष मे यस्मिन् यज्ञे समाराध्या देवी श्रीजगदम्बिका तत्प्रीत्यर्थमहं यज्ञं करोमि विधिपूर्वकं तच्छ्रुत्वा सौनिमेर्वाक्यं वसिष्ठप्राह भूपतिमिन्द्रेण पराशक्तिमकं कर्तुम् उद्युक्तपाकशासनः सदीक्षां गमितो देवः पञ्चवर्षशतात्मकं तस्मात् त्वमन्तरं धावत् प्रतिपालय पार्थिव इन्द्रयज्ञे समाप्तेऽत्र कृत्वा कार्यं दिवस्पतेः आगमिष्याम्यहं राजं तावत् त्वं प्रतिपालय राजोवाच मया निमन्त्रिताः चान्ये मुनयो यज्ञकारणात् संभारा संभृता सर्वे पालयामि कथं गुरो इक्ष्वाकूणां कुले ब्रह्मन् गुरुस्त्वं वेदवित्तमः
कथं त्यक्त्वाद्य मे कार्यमुद्यतो गन्तुमाशु वै न ते युक्तं द्विजश्रेष्ठ यदुत्सृज्य मकं मम गन्धासि धनलोभेन राजापि विमना भूत्वा गौतमं प्रत्युपूजयत् यज हिमवत्पार्श्वे सागरस्य समीपतः दक्षिणा बहुला दत्ता विप्रेभ्यो मखकर्मणि निमिना पञ्चसाहस्री दीक्षा तत्र कृता नृपरिद्विजपूजिता कामं धनैर्गोपैर्मुदायुधाः शक्रयज्ञसमाप्ते तु पञ्चवर्षशतात्मके यः जगाम वसिष्ठस्तु राज्ञः सत्र दिदृक्षया आगत्य संस्थितस्तत्र दर्शनार्थ तं नृपस्य च तथा राजा प्रसुप्तस्तु निद्रयापहृतो वृषं नासो प्रबोधितो वृद्ध्यैः नागत्तु मुनिनृपः वसिष्ठस्य ततो मन्युः भ्रातुर्भूतो मानतः शापं च दत्तवांस्तस्मै राज्ञे मन्युवशं गतः यस्मात् त्वं मां गुरुं त्यक्त्वा कृत्वान्यं गुरुमात्मनः दीक्षितोऽसि बलान् मन्दः मामवज्ञाय पार्थिव वारितोऽपि मया तस्मात् विदेहस्त्वं भविष्यसि पदद्विदं शरीरं ते विदेहो भव भूपते व्यासोवाच इति तद्व्याहृतं कृत्वा राज्ञस्तु परिचारकाः सत्यप्रबोधयामासुः मुनिमाशु माहू प्रकोपितं कुपितं तं समागत्य राजा विगतकल्मषः उवाच वचनं श्लक्ष्णं हेतुगर्भं च युक्तिमत् मम दोषो न धर्मज्ञ गतस्त्वं तृष्णया कुलः हित्वा संतोषे ब्राह्मणश्रेष्ठ जानन् धर्मस्य विनिश्चयं पुत्रोऽसि ब्रह्मणः साक्षात् वेद वेदाङ्गवित्तमः न वेत्सि विप्रधर्मस्य गतिं सूक्ष्मां दुरत्ययाम् आत्मदोषं मयि ज्ञात्वा मृषा मां शब्दमिच्छसि ज्यात्यस्तु सुजनैः क्रोधः चण्डालादको यतः वृथा क्रोधपरीतेन मयि शापप्रपादितः तवापि च बदद्वद्य देहोऽयं क्रोधसंयुतः एवं शब्दो मुनिराज्ञा राजा च मुनिना तथा परस्परं प्राप्य शापं दुःखितौ तौ बभूवतु वसिष्ठद्विति चिन्तार्थो ब्रह्माणं शरणं गतः निवेदयामास तथा किं करोमि पितः प्राप्तं कष्टं काय प्रपादजम् अन्यदेह समुद्भक्तौ जनकं वत साम्प्रतं तथा मे देह संयोगः पूर्ववत्समबध्यतां यादृशं ज्ञानमेतस्मिन् देहे तत्र तु तत्पितः समर्थोऽसि महाराज प्रसादं कर्तुमर्हसि वसिष्ठस्य वच श्रुत्वा ब्रह्मा प्रोवाच तं सुदं मित्रवर्णयोत्तेजः त्वं प्रविश्य शिरो भव तस्मादयो निजकाले भविता त्वं संशयः पुनर्देहं समासाद्य धर्मयुक्तो भविष्यसि भूतात्मा वेदवित् कामं सर्वज्ञः सर्वपूजितः एव मुक्ता तदा पित्रा प्रययौ वरुणालयं कृत्वा प्रदक्षिणां प्रीत्या विवेश स तयोर्देहे मित्रवर्णयो किल जीवांशेन वसिष्ठोऽथ त्यक्त्वा देहमनुत्तमं कदाचित् दूर्वशी राजन्नागता वरुणालयं यदृच्छया वरारोह सखी गणसमावृता धृत्वा ताम् अप्सरां दिव्यां रूपयौवनसंयुतां जातौ कामातुरौ देवौ तदा मुतामूच दुर्नृप विवशौ चारु सर्वाङ्गीं देवकन्यां मनोरमाम् आवां त्वमनवद्याङ्गी वारयस्व समाकुलौ विहरस्व यथा कामं स्थानेऽस्मिन् वरवर्णिने ततोक्ता सा तदो देवी ताभ्यां तत्र स्थितावशा कृत्वा भवं तिरं देवी मित्रवर्णयोर्गृहे योस्तु पतितं वीर्यं कुम्भे दैवादनावृते तस्माज्जातो मुनिराजन् द्वावेवाति मनोहरौ अगस्त्य प्रथमस्तत्र वसिष्ठ चाप परस्तथा मित्रवर्णयोर्वीर्यात् तापसा वृषि सप्तमौ प्रथमस्तु वनं प्राप्तो बाल एव महातपः इक्ष्वाकुस्तु वसिष्ठं तं आलम्बव्रे पुरोहितं वंशस्यास्य सुखार्तं ते
पालयामास पार्थिवविशेषेण मुनिं ज्ञात्वा प्रीत्या युक्तो बभूवः यत्तत्ते सर्वमाख्यातं वसिष्ठस्य च कारणं शापाद्देहेन्दरप्राप्तिः मित्रवर्णयो कुले इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां षष्ठस्कन्धे वसिष्ठस्य मैत्रावरुणिरिति नाम वर्णनं नाम चतुर्दशोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।